सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। द्वितीयः श्लोकः। मनोज्ञनैश्रेयसकाननाद्यैरनेकवापी मणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः। पदच्छेदः। मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापीमणिमन्दिरैः च अनोपमं तं भवतः निकेतं मुनीश्वराः प्रापुः अतीतकक्ष्याः। अन्वयः। मुनीश्वराः अतीतकक्ष्याः सन्तः मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापीमणिमन्दिरैः च अनोपमं भवतः तं निकेतं प्रापुः। वैकुण्ठनिलयं वर्णयति। मुनीश्वराः मुनीनाम् ईश्वराः ऋषीणां श्रेष्ठाः ते सनकादयः। अतीतकक्ष्याः अतीताः अतिक्रान्ताः कक्ष्याः प्रकोष्ठाः यैः ते अतीतकक्ष्याः। भागवते तस्मिन्नतीत्य मुनयः षडसज्जमानाः कक्षाः समानवयसावथ सप्तमायाम्। तस्मिन् असज्जमानाः आसक्तिहीनाः मुनयः सनकादयः षड् कक्षाः अतीत्य सप्तमायाम् इति अग्रे श्लोकः अस्ति। एवं षड् कक्ष्याः अतीत्य सप्तम्यां भगवतः स्थितिः इति प्रसिद्धिः। परिखा प्राकारादिविभक्ताः षट्कक्षाः अतीत्य भवननिकटस्थां सप्तमीं कक्षां प्रापुः। इदानीं वैकुण्ठनिलयस्य विशेषमाह। मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापीमणिमन्दिरैः च अनोपमम्। मनोज्ञनैश्रेयसकाननाद्यैः नैश्रेयसम् इति मनोहरम् उद्यानमस्ति। तत्र कल्पकवृक्षाः सन्ति। मनसा जानाति इति मनोज्ञं यद्वा मनः ज्ञापयति तोषयति इति। मनोहरं सुन्दरं रुचिरं चारु सुषमं साधु शोभनं कान्तं मनोहरं रुच्यं मनोज्ञं मंजु मंजुलम् इति अमरे। मनोज्ञं नैश्रेयसम् एव काननम् आद्यं येषां तैः सर्वऋतुशोभादिभिः अतिमनोहरैः नैश्रेयसकाननाद्यैः निःश्रेयसं कैवल्यमेव मूर्तिमत्वेन स्थितमिति नैश्रेयसं नाम काननम् उद्यानं तदाद्यैः। सर्वेषु अपि ऋतुषु अत्यन्तमनोहरः सः एव मोक्षः स एव मूर्तिमत्वेन स्थितम् उद्यानम् आद्यं येषां तैः इत्यर्थः। मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापीमणिमन्दिरैः अनेकानि वाप्यो मणिखचितानि मन्दिराणि च तैः अनेकाभिः दीर्घिकाभिः तथा अनेकैः रत्नमयैः भवनैश्च तैः उपलक्षितम् अनोपमम् ईषदुपमा ओपमा अविद्यमाना ओपमा यत्र तं स्वल्पमपि सदृशवस्त्वन्तररहितम् अतुल्यम् अनुपमम्। ओपमा ईषत् सादृशम् इत्यर्थः। अविद्यमाना ओपमा यत्र तम् अनोपमम् सर्वलोकाभिवन्द्यम् अनोपमं भवतः तं निकेतं भगवतः विष्णोः तं निकेतं सर्वलोकाभिवन्द्यतया प्रसिद्धम् आवासस्थानं वैकुण्ठाख्यं श्रीनारायणस्य वासगृहं निकेतं निकेतनं प्राप्तवन्तः मुनीश्वराः भगवन्निलयस्य सप्तमकक्ष्यां प्राप्ताः। प्रपूर्वकात् आप्नोतेः लिट्लकारे परस्मैपदे प्रथमपुरुष बहुवचनम्। भागवते 12 श्लोकाः सन्ति वैकुण्ठवर्णनार्थम्।
तृतीये स्कन्धे 15 अध्याये। ततः एकं श्लोकं सूचयामि। यत्र नैश्रेयसं नाम वनं कामदुघैर्द्रुमैः सर्वऋतुश्रीभिर्विभ्राज कैवल्यमिव मूर्तिमत्। यत्र यस्मिन् वैकुण्ठे सर्वऋतुश्रीभिः कामदुघैः अभीष्टप्रदैः द्रुमैः वृक्षैः विभ्राजत् मूर्तिमत् कैवल्यमिव नैश्रेयसं नाम वनम् उद्यानम् अस्ति। मुनिश्रेष्ठाः ते सनकादयः षट्कक्ष्याः अतीत्य सप्तम्यां कक्षायां स्थितं। सर्वेषु अपि ऋतुषु अत्यन्तमनोहरत्वेन मोक्षः एव मूर्तिरूपेण स्थितत्वात् नैश्रेयसपदव्यपदेशोद्यानादिभिः तथा अनेकाभिः वापीभिः एवं रत्नखचितैः भवनैश्च उपलक्षितं स्वल्पमपि सदृशवस्त्वन्तररहितं भगवतः विष्णोः वैकुण्ठाख्यम् आवासस्थानं प्रापुः इति सारः। मनोज्ञनैश्रेयसकाननाद्यैरनेकवापीमणिमन्दिरैश्च अनोपमं तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः।